नमस्ते प्रिय प्रेक्षकाः। अत्र कल्याणवर्मणः सारावल्याः समुद्धृतः चतुर्ग्रहयोगनिरूपणमेव अहमत्र करोमि। अत्र चतुर्ग्रहयोगे आगताः ग्रहाः त्रयः शुभग्रहाः एकः शुभग्रहश्च भवति। अत्र शुभग्रहाः चन्द्रः गुरुः शुक्रश्च पावग्रहः शनिश्च। योगेस्मिन् जातः नरः कीदृशः भवति इति कल्याणवर्मा एवं रीत्या विशदीकरणं करोति च। मात्रारहितसुभगः त्वग्दोषी दुःखितो भ्रमणशीलः बहुभाषी सत्यरथः शशि गुरु भृगु सौरभिः सहितैः। योगेस्मिन् जातः जनः मातृरहितः भवति। योगेस्मिन् प्रथमं वाक्यम् एतद् भवति, सः मातृरहितः भवति, सः मात्रारहितः भवति इत्यर्थः। मात्रारहितः मातृरहितः, सः मातृहीनः भवति इत्यर्थः। सः अस्य शैशवकाले एव स्वस्य मात्राहीनः मात्रारहितः भवति इति अस्य श्लोकस्य प्रथमपदस्य अर्थः। पुनश्च सः सुभगः भवति, सः सौभाग्ययुक्तः भवति इत्यर्थः। सः त्वग्दोषी भवति, सः त्वग्रोगी भवति, चर्मरोगी भवति इत्यर्थः। पुनः सः दुःखितः भवति, सः दुःखेन सहितः भवति इत्यर्थः। सः सञ्जातदुःखः भवति। पुनः सः भ्रमणशीलः भवति। भ्रमणं शीलं यस्य सः भ्रमणशीलः, सः परिभ्रमणशीलः भवति, सः सञ्चारप्रियः भवति इत्यर्थः। पुनः सः बहुभाषी भवति। बहुं भाषितं शीलम् अस्य इति बहुभाषी। सः वाचाडोवः भवति। पुनः सः सत्यरथः भवति। सत्यरथिः अस्य अस्ति इति सत्यरथिः। सः सत्यविषये रथः भवति इत्यर्थः। सत्यरथिः। धन्यवादः।